शालिग्रामस्तोत्रम्। अस्य श्रीशालिग्रामस्तोत्रमन्त्रस्य श्रीभगवान् ऋषिः नारायणो देवता अनुष्टुप्छन्दः श्रीशालिग्रामस्तोत्रमन्त्रजपे विनियोगः। युधिष्ठिर उवाच श्रीदेवदेवदेवेश देवतार्चनमुत्तमम् तत्सर्वम् श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तम। श्रीभगवानुवाच गण्डक्याम् चोत्तरे तीरे गिरिराजस्य दक्षिणे 10 योजनविस्तीर्णा महाक्षेत्रवसुन्धरा। शालिग्रामो भवेद्देवो देवी द्वारावती भवेत् उभयोः सङ्गमो यत्र मुक्तिस्तत्र न संशयः। शालिग्रामशिला यत्र यत्र द्वारावती शिला उभयोः सङ्गमो यत्र मुक्तिस्तत्र न संशयः। आजन्मकृतपापानाम् प्रायश्चित्तम् य इच्छति शालिग्रामशिलावारि पापहारि नमोऽस्तु ते। अकालमृत्युहरणम् सर्वव्याधिविनाशनम् विष्णोः पादोदकम् पीत्वा शिरसा धारयाम्यहम्। शङ्खमध्ये स्थितम् तोयम् भ्रामितम् केशवोपरि अङ्गलग्नम् मनुष्याणाम् ब्रह्महत्यादिकम् दहेत्। स्नानोदकम् पिबेन्नित्यम् चक्राङ्कितशिलोद्भवम् प्रक्षाल्य इति तत्तोयम् ब्रह्महत्याम् व्यपोहति। अग्निष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलमवाप्नोति विष्णोर्नैवेद्यभक्षणात्। नैवेद्ययुक्ताम् तुलसीम् च मिश्रिताम् विशेषतः पादजलेन विष्णोः योष्णाति नित्यम् पुरतो मुरारेः प्राप्नोति यज्ञायुतकोटिपुण्यम्। खण्डिता स्फुटिता भिन्ना अग्निदग्धास्तथैव च शालिग्रामशिला यत्र तत्र दोषो न विद्यते। न मन्त्रः पूजनम् नैव न तीर्थम् न च भावना न स्तुतिर्नोपचारश्च शालिग्रामशिलार्चने। ब्रह्महत्यादिकम् पापम् मनोवाक्कायसम्भवम् शीघ्रम् नश्यति तत्सर्वम् शालिग्रामशिलार्चनात्। नानावर्णमयम् चैव नानाभोगेन वेष्टितम् तथा वरप्रसादेन लक्ष्मीकान्तम् वदाम्यहम्। नारायणोद्भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तम् वदाम्यहम्। कृष्णे शिलातले यत्र सूक्ष्मम् चक्रम् च दृश्यते सौभाग्यम् सन्ततिम् धत्ते सर्वसौख्यम् ददाति च। वासुदेवस्य चिह्नानि दृष्ट्वा पापैः प्रमुच्यते श्रीधरः सुकरे वामे हरिद्वर्णस्तु दृश्यते। वाराहरूपिणम् देवम् कूर्माङ्गैरपि चिह्नितम् गोपदम् तत्र दृश्येत वाराहम् वामनम् तथा। पीतवर्णस्तु देवानाम् रक्तवर्णम् भयावहम् नारसिंहो भवेद्देवो मोक्षदम् च प्रकीर्तितम्
शङ्खचक्रगदाकूर्माः शङ्खो यत्र प्रदृश्यते शङ्खवर्णस्य देवानाम् वामे देवस्य लक्षणम् दामोदरम् तथा स्थूलम् मध्ये चक्रम् प्रतिष्ठितम् पूर्णद्वारेण सङ्कीर्णा पीतरेखा च दृश्यते छत्राकारे भवेद्राज्यम् वर्तुले च महाश्रियः चपटे च महादुःखम् शूलाग्रे तु रणम् ध्रुवम् ललाटे शेषभोगस्तु शिरोपरि सुकाञ्चनम् चक्रकाञ्चनवर्णानाम् वामदेवस्य लक्षणम् वामपार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गळम् लक्ष्मीनृसिंहदेवानाम् पृथग्वर्णस्तु दृश्यते लम्बोष्ठे च दरिद्रम् स्यात् पिङ्गळे हानिरेव च लग्नचक्रे भवेद्व्याधिर्विदारे मरणम् ध्रुवम् पादोदकम् च निर्माल्यम् मस्तके धारयेत् सदा विष्णोर्दृष्टम् भक्षितव्यम् तुलसीदलमिश्रितम् कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा शालिग्रामशिलाबिन्दुर्हत्याकोटिविनाशनः तस्मात् सम्पूजयेद्ध्यात्वा पूजितम् चापि सर्वदा शालिग्रामशिलास्तोत्रम् यः पठेच्च द्विजोत्तमः स गच्छेत्परमम् स्थानम् यत्र लोकेश्वरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकम् स गच्छति दशावतारो देवानाम् पृथग्वर्णस्तु दृश्यते ईप्सितम् लभते राज्यम् विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्यानाम् अगम्यागम्यकोटयः ताः सर्वा नाशमायन्ति विष्णुनैवेद्यभक्षणात् विष्णोः पादोदकम् पीत्वा कोटिजन्माघनाशनम् तस्मादष्टगुणम् पापम् भूमौ बिन्दुनिपातनात्।